ब्रह्मचारी मतपाथोधु बालानपि निनीशतां धीमतां कोऽपि गोपालकोटैवास्तुना। वाक्यार्थस्य लौकिकवाक्यस्य अप्रामाण्यम् अधिगतार्थत्वात् इति प्राभाकरमतम् अस्माभिः ह्यः दृष्टम्। इदानीं तस्य प्रत्याख्यानं भाट्टमतरीत्या प्रस्तूयते अत्र। तदिदम् अयुक्तम्। व्यभिचार विशङ्काम् अपि अनादृत्येन्द्रियादिवत् स्वमर्थमभिधातुं किं समर्थान् पदावली। प्रथमतः इदमुच्यते यथा चक्षुरिन्द्रियम् आत्ममनस्संयोगानन्तरं विषयेन्द्रियसंयोगानन्तरं व्यभिचार शङ्काम् अनादृत्यैव साक्षादेव ज्ञानं जनयति, तथा शब्दोऽपि साक्षादेव, शब्दो नाम वाक्यम् उच्चरितं श्रुतं सत् साक्षादेव अर्थबोधं जनयति। मध्ये या भवता व्यभिचारशङ्का प्रतिपाद्यते उपस्थाप्यते तदुत्तरञ्च अर्थबुद्धिपुरस्सरमनेन वाक्यम् उच्चरितमिति कृत्वा तस्य अर्थबोधः तत्र च संसर्गज्ञानस्य जातत्वात् अनधिगतत्वबाधः इत्यादि या प्रक्रिया उच्यते तां विनापि शब्दात् साक्षात् चक्षुरिन्द्रियादिवत् बोधः दृष्टो अस्ति, अनुभवे वर्तते इति कृत्वा प्रक्रियया लौकिकवाक्यस्य अप्रामाण्यं वक्तुं न शक्यते। तात्पर्यमपि सुज्ञानं स्वतो ज्ञानानुमां विना यथा वेदे तथा चान्येष्वनालोचितकर्तृषु। तात्पर्यज्ञानस्य कृते अपि तैः प्रदर्शितमासीत् तात्पर्यज्ञानेन भवतु खलु शाब्दबोधः इति शङ्कायां तात्पर्यज्ञानम् अपि वक्तुः तादृश अन्वयार्थ ज्ञातृत्वानुमितिं विना न भवति। यावत् इदं न ज्ञायते अयम् एतादृश संसर्गम् अवबुद्ध्यैव वाक्यमुच्चरितवान् अस्ति तावत्पर्यन्तं तस्य तस्मिन् संसर्गे संसर्गविषयक विशिष्टार्थे तात्पर्यमस्ति इत्यपि न ज्ञायते। अतः तात्पर्यमपि दुष्करमेव दुर्ज्ञातमेव भवति, ज्ञातुं दुष्करं भवति इति तैः तथापि प्रतिपादितं। परन्तु तात्पर्यमपि सुज्ञानं स्वतो ज्ञानानुमां विना तस्य एतादृश संसर्ग अवबोध पूर्वकमेव तात्पर्यज्ञानं भवति इति न। इदमपि दृष्टम्, अनुभवे इदमपि दृष्टं वर्तते। अप्रामाण्यप्रतिसन्धानं विना अथवा व्यभिचारशङ्कां विना वक्त्रभिप्रायः वाक्ये श्रुते सति अवगम्यमानः दृश्यते, अथवा तदुभयमपि न संगच्छते। विशिष्य च अग्रे अस्य प्रत्याख्याने हेतौ कः दोषः इति कथ्यते। वक्तृज्ञानानुमानान्तं यदि च प्रतिपाल्यते तर्हि तस्याप्यशक्यत्वात् भग्नाशः किं करिष्यति। यदि एवं अनुमानान्तं प्रक्रिया सर्वापि कर्तव्या तर्हि तस्याप्यशक्यत्वात् इयं या प्रक्रिया वर्तते तात्पर्यज्ञानं तद् अग्रिम कथ्यमानरीत्या तद् न संभवति। कथमिति प्रतिपाद्यते। भवद्भिः हेतुत्वेन उक्तमस्ति आप्तप्रणीतत्वम् अस्य वाक्यस्य। तर्हि आप्तप्रणीतत्वं खल्वत्र हेतुत्वेन उक्तम्। क्षम्यताम्। आप्तवाक्यम् अस्ति इति कृत्वा इदं संसर्गावबोधपूर्वकमेव वाक्यं वर्तते। अतः संसर्गावबोधः भवता अनुमीयते आप्तत्वात् तस्य। तर्हि आप्तत्वं कथं ज्ञायते इत्यत्र विवादः इदानीं क्रियते। आप्तत्वञ्च भ्रान्त्याद्यभावो अभिमतः। सः आप्तः इत्युक्तौ सः यद् वदति तद् विषयकम् अथवा सामान्यतः सः भ्रान्तो नास्ति इत्यादि अस्माभिः अवगम्यते। भ्रान्तिश्च अस्य पुरुषस्य नास्त्येवेति क्वचिदपि न निरूपयितुं शक्यते। एवं तु नैव भवितुमर्हति यत् वक्ता भ्रान्तः नास्ति इति। इदानीं इदं सामान्यतः उच्यते, तस्मिन् काले इति न, तस्मिन् वाक्यविषये अपि इति न। इयं या पङ्क्तिः सा सामान्यतः कस्यापि पुरुषस्य कदापि भ्रान्तिः न भवति इति तु वक्तुं न शक्यते इति तात्पर्यम्। एवञ्च भ्रान्तिः दोषवशात् भवितुमर्हति, तर्हि अयं सर्वथा भ्रान्तः सर्वदा इति तु वक्तुं न शक्यते। तस्य कृते अग्रे उच्यते प्रतिबन्धितया ऋषीणामपि भ्रान्तिः आशङ्क्यते किमङ्ग पुनरर्वाचीनानाम् इत्युक्तत्वात्। तेषामपि सर्वदा
प्रतिभानं तथादृशम् एव भवति इति न क्वचित् उपलभ्यते। अतः सामान्यमनुष्याणां तु भ्रान्तिः अवश्यं भवितुम् अर्हति। तर्हि सर्वथा अभ्रान्तत्वानुमानम् इदं कर्तुं न शक्यते। एवं अस्मिन् देशे काले वा अस्य भ्रान्तिर्नास्ति इत्यपि दुर्निरूपम्। इदानीं कथनकाले सः अभ्रान्तः इति अवगन्तुमपि क्लेशः। तस्य वाक्यार्थावगमात् प्राग् एतस्य अवगमने क्लेशः अस्ति अग्रे प्रतिपादितरीत्या। यतोहि वाक्यो उच्चारणकाले तु सः भ्रान्तो वा अभ्रान्तो वा इति तु वक्तुं न शक्यते। सा प्रक्रिया कथमस्ति? सा संवादिप्रवृत्तिजनकत्वात् तस्य अभ्रान्तत्वम् अस्माभिर्निश्चेतव्यम्। तर्हि तस्मिन् काले वाक्योच्चारणकाले वाक्यश्रवणकाले अभ्रान्तत्वानुमितिः अथवा अभ्रान्तत्वस्य ज्ञानम् इदं तु किञ्चित् दुष्करमेव। अतएव उच्यते एवम् अस्मिन् देशे काले वा अस्य भ्रान्तिर्नास्ति इत्यपि दुर्निरूपमेव। तस्मात् अन्ततः अस्मिन् वाक्यार्थे अस्य भ्रमो नास्ति इति वाक्यार्थज्ञानपुरस्सरमेव भ्रान्तिर्निवारणीया। कदा इयं भ्रान्तिः निवारयितुं शक्यते? यः अर्थः अस्य वाक्यस्य प्रतीयते सः अर्थः यथार्थः उपलभ्यते, यथा अनेन कथितः तथैव उपलभ्यते प्रमाणान्तरेण तस्य प्रतिपत्तिः तथैव भवति चेत् तर्हि अस्य वाक्यार्थस्य विषये अयं भ्रान्तो नास्ति। इयमेव एका रीतिः वर्तते अस्य तस्मिन् अर्थे अभ्रान्तत्वं। तर्हि तादृशः प्रयत्नः इदं यद् ज्ञानम् अभ्रान्तत्वज्ञानम् इदं ज्ञानं वाक्यार्थ अवगम उत्तरकालीनमेव भवितुमर्हति। अस्मिन् काले अस्मिन् वाक्यार्थे अस्य भ्रमो नास्ति इति वाक्यार्थबोधोत्तरमेव उच्चरितवाक्यार्थबोधोत्तरमेव भवितुमर्हति, तत्प्राक् न। अतः भवतां यः हेतुः भवद्भिः उपन्यस्तः आप्तप्रणीतत्वादिति तदाप्तप्रणीतत्वं पूर्वं निर्धारयितुं न शक्यते एतद्विषये इति। तस्मात् अन्ततः अस्मिन् वाक्यार्थे अस्य भ्रमो नास्ति इति वाक्यार्थज्ञानपुरस्सरमेव भ्रान्तिर्निवारणीया। अतः वाक्यार्थावगमात् पूर्वम् आप्तत्वम् असिद्धमेव। मुख्यः हेतुः अयमेव वर्तते। वाक्यार्थ अवगमात् पूर्वं तस्य अभ्रान्तत्वं निश्चेतव्यं, तस्य आप्तत्वं निश्चेतव्यं, तत्तु न शक्यते। इति कथं तेन अनुमीयते इति हतं गुरुमतम्। अनेनैव प्रकारेण ये शब्दम् अतिरिक्तं प्रमाणं न स्वीकुर्वन्ति अपि तु अनुमाने एव शब्दप्रमाणस्य अन्तर्भावः, तेषु वैशेषिकाः बौद्धाश्च वर्तन्ते प्रमाणद्वयवादिनः। तर्हि तेषामपि प्रत्याख्यानम् अत्रैव क्रियते अग्रे। एवं लौकिकशब्दानाम् अनुमानत्ववारणात् सर्वशब्दानुमानत्ववादिनोऽपि खेदिताः। अत्रैव लौकिकवाक्यानां प्राभाकरसम्मतं यत् लौकिकवाक्यानाम् अप्रामाण्यं तस्य प्रत्याख्यानेनैव ये सर्वेषामपि वाक्यानां शाब्दप्रमाजनकत्वं नास्ति अपि तु अनुमानविधेयैव तत्र शब्दे यः वाक्येन यः अर्थः भवद्भिः अवबुध्यते सः अनुमानेन अवबुध्यते, न तु शब्देन किञ्चित् अतिरिक्तं उत्पाद्यते इति ये वदन्ति तेषामपि प्रत्याख्यानम् अनयैव रीत्या भवति। यतोहि ते अपि आप्तवाक्यत्वमेव तत्र आप्तप्रणीतत्वम् आप्तवाक्यत्वमेव अनुमाने उपस्थापयन्ति। तस्मिन् विषये च तस्य आप्तत्वनिश्चयः वाक्यार्थावगमात् प्राक् भवितुं नार्हति। द्विप्रमाणा हि काणादादयो आदिशब्देन बौद्धानां ग्रहणं गुरूक्तप्रकारेणैव अर्थात् प्राभाकरमतानुसारेणैव सर्ववाक्यार्थानाम् अनुमेयत्वम् आहुः। वाक्यार्थस्य अनुमेयत्वं ते साधयन्ति। तेऽपि अनेनैव निरसनीयाः। अनेनैव प्रकारेण तेषामपि निरासः वक्तव्यः, तदस्माभिर्ज्ञातव्यम्। तैरपि हि निर्दोषवाक्यत्वादिभिरेव वाक्यार्थो अनुमातव्यः। यदि वाक्यार्थस्य अनुमानं कर्तव्यं चेत् तत्र अवश्यं पूर्वं भवद्भिः आप्तवाक्यत्वमेव वक्तव्यं। यतोहि जायमानं ज्ञानं प्रमात्मकमेव जायते।
तर्हि अस्य प्रमात्मकस्य ज्ञानस्य सर्वोऽपि करणव्यापारः प्रमात्मकः वक्तव्यः। तथा सति वक्तुः आप्तत्वनिश्चयः आवश्यकः, अन्यथा इदं ज्ञानं प्रमात्मकं न स्यात् इति कृत्वा अयं भवन्मतेऽपि दोषः। तच्च वाक्यार्थनिरूपणपुरस्सरमेव निरूपणीयम् इति निर्दोषत्वञ्च भ्रान्त्यादिराहित्यं तच्च वाक्यार्थनिरूपणपुरस्सरमेव निरूपणीयम् इति पूर्वोक्तप्रकारेण तेषामपि हेत्वसिद्धिरेव इत्यास्तां तावत्। एवञ्च तन्मते अपि अयमेव हेत्वसिद्धिरूपदोषः यः प्राभाकराणां मते। तद् एवं लौकिकं वैदिकम् अपि शाब्दं सिद्धम्। एवञ्च द्विविधस्यापि वाक्यस्य समाना एव रीतिः वाक्यार्थावगमे, अतः उभयमपि प्रमाणम् एव। तत्र दुष्टवक्तृप्रणीतत्वदोषशब्दे यदा भवेत् तदा स्याद् व्यभिचारोऽपि पौरुषेये गिरां क्वचित्। एवं न अस्माभिः उच्यते यत् सर्वाण्यपि पौरुषेय वाक्यानि प्रमात्मकशाब्दबोधमेव अथवा दोषः नास्त्येव, सर्वत्र सत्यवादित्वमेव वर्तते इति न। वक्ता यादृशः तादृशं वाक्यम्, अतः क्वचित् इदं भवति। तेन सर्वाण्यपि पौरुषेयवाक्यानि अप्रमाणभूतानि इति तु न। दुष्टवक्तृप्रणीतत्वमेव दोषः तत्र। कः दोषः? व्यभिचारे सति तस्य अप्रामाण्ये सति पौरुषेये गिरां दुष्टवक्तृप्रणीतत्वमेव दोषः। अयञ्च दोषः वेदे न भवति। अपौरुषेये वेदे तु पुरुषस्पर्शसङ्गतः कलङ्को न विशङ्क्येत। तत् कुतो व्यभिचारिता? तत्र तु नित्यत्वात् दुष्टपुरुषप्रणीतत्वं तस्य वाक्यस्य भवितुमेव नार्हति इति कृत्वा तस्य सर्वथा प्रामाण्यमेव। वैदिकञ्च विधिमन्त्र अर्थवादभेदेन उपदेशादिदेशभेदेन च बहुविधम् इत्यादि तु परिमितकथया न बोधयितुं शक्यते इति उपरम्यते। एवञ्च उपसंहारः क्रियते अस्य वैदिकवाक्यस्य प्रकारभेदाः ये सन्ति, विधिमन्त्रनामधेय निषेधार्थवादात्मकाः एवं उपदेशातिदेशभेदेन उपदेशस्यापि प्रकाराः अतिदेशस्यापि प्रकाराः, ते सर्वेपि अत्र संक्षेपेणापि कथ्यते चेदपि विस्तारो भवति इति कृत्वा एतावत् एव उक्त्वा विरम्यते। तर्हि इतः परं एतस्यैव शब्दपरिच्छेदस्यैव सम्बन्धिविषयः शब्दस्य द्रव्यत्वं नित्यत्वं विभुत्वादिकं तद् अस्मिन्नेव ग्रन्थे अग्रे द्रव्यनिरूपणावसरे 208 इत्यत्र पुटे वर्तते। अतः तस्य किञ्चित् चिन्तनं कुर्मः। श्रोत्रमात्रेन्द्रियग्राह्यः शब्दशब्दत्वजातिमान् द्रव्यं सर्वगतो नित्यः कुमारिलमतेमतः। अस्माभिः आकाशगुणत्वेन शब्दः तर्कसङ्ग्रहादिरीत्या ज्ञायते। इदानीं तस्यैव पूर्वपक्षत्वेन अत्र स्थापनं कृत्वा एतन्मतिरीत्या शब्दस्य स्वरूपं कीदृशमस्ति इति निरूप्यते। श्रोत्रमात्रेन्द्रियग्राह्यः इति तु समानम्। शब्दः शब्दत्वजातिमान् इत्यत्रापि विमतं नास्ति किञ्चित्। द्रव्यम् इत आरभ्य स्वमतं वर्तते। एतादृशशब्दः द्रव्यं सर्वगतः नित्यः। एवञ्च द्रव्यत्वं सर्वगतत्वं नित्यत्वञ्च द्रव्ये कुमारिलमते मतः इत्युक्तौ तादृशः शब्दः अत्र मतः। कथं शब्दस्य द्रव्यत्वं नित्यत्वं विभुत्वञ्च इति क्रमेण अत्र निरूप्यते। तस्य कृते च प्रमाणानि प्रदर्श्यन्ते। तत्र श्रोत्रग्राह्यत्वे शब्दस्य न विवादः, इदं तु सम्मतं। श्रोत्रेन्द्रियम् अत्र दिक् तत्र आकाशः एतावानेव भेदः, परन्तु श्रोत्रग्राह्यत्वं तु शब्दस्य वर्तते। एवञ्च तस्य प्रत्यक्षं भवति। शब्दत्वं नाम जातिः जातिनिर्णये वर्ण्यते च। तत्र सामान्य तस्य कथं सामान्यत्वं वर्तते इत्यपि तत्र उच्यते शब्दत्वस्य। इतः परम् अग्रिमविषयः वियद्गुणत्वं शब्दस्य केचिदूचुर्मनीषिणः
प्रत्यक्षादिविरोधात् तद् भट्टपादैरुपेक्ष्यते। वियद्गुणत्वं शब्दस्य आकाशगुणत्वं मनीषिणः केचित् ऊचुः। तत्र कः दोषः इत्युक्तौ प्रत्यक्षविरोधः एवं आदिविरोधः इत्यनेन प्रत्यक्ष अनुमानादिविरोधः तत्र क्रमेण प्रदर्श्यते। तत्र प्रथमतः प्रत्यक्षविरोधः कथमिति प्रतिपाद्यते। तत्र गुणस्य सर्वत्र साश्रयतया प्रतीयमानत्वात् इह च निराश्रयतयैव प्रतीति दर्शनात् प्रत्यक्षविरोधः। अत्र किं प्रतिपाद्यते इत्युक्तौ यत्र यत्र गुणस्य अस्माभिः ज्ञानं दृष्टम् इन्द्रियादिभिः तत्र सर्वत्र केवलस्य गुणस्य ज्ञानं कुत्रापि न भवति, अपि तु गुणः क्वचित् आश्रितः एव अस्माभिः ज्ञायते। एवं च स्वाश्रयेण सह एव, यथा यदि नीलो घटः इति अस्माभिर्ज्ञायते चेत् तत्र केवलं नीलरूपम् अस्माभिर्ज्ञायते इति न, नीलरूपेण सह नीलरूपस्य आश्रयः घटोऽपि अस्माभिर्ज्ञायते। इयमेव स्थितिः सर्वत्र। तत्र सन्निकर्षदृष्ट्या चिन्तयामश्चेत् तेन सह सन्निकर्षे एव द्रव्यं विना न भवति। तर्हि आश्रयतया एव आश्रयेण सह एव स्वाश्रयेण सह एव सर्वेषां गुणानां भानम् इति अस्माभिः सर्वत्र दृश्यते। इदानीं शब्दविषये तथा नास्ति। शब्दः अस्माभिः केवलं शब्दः इत्येव अनुभूयते। यदा शब्दः श्रूयते तदा एवं प्रतीतिः नास्ति आकाशवत् शब्दवद् आकाशस्य ज्ञानं जातम् उत आकाशाश्रितस्य शब्दस्य ज्ञानं जातम् इत्यादि प्रतीतिः नास्ति। यथा लोके प्रतीयते तदनुसारेण चिन्तनं क्रियते चेत् केवलः शब्दः प्रतीयमानः अस्ति। व्यवहारोऽपि तथैव अनुभवोऽपि तथैव। किं श्रूयते? शब्दः श्रूयते। तर्हि अयं निराश्रयतया ज्ञानविषयी भवति, ज्ञानविषयो भवति। अतः एव अयं न गुणः इति उच्यते। निराश्रयतयैव प्रतीति दर्शनात् प्रत्यक्षविरोधः। एवं च प्रत्यक्षविरोधः अत्र वर्तते। शब्दः द्रव्यम्। इदानीम् अनुमानस्य कथं विरोधः इति प्रदर्श्यते। शब्दः द्रव्यं साक्षात् अक्षसम्बन्ध साक्षात्कार्यत्वात् घटवत्। घटस्य साक्षात् अक्षसम्बन्ध साक्षात्कार्यत्वं वर्तते। नाम संयोगसम्बन्धेन नैयायिकरीत्या चिन्तयामश्चेत् भवति प्रत्यक्ष। तर्हि तद्वदेव शब्दस्यापि दृष्टं साक्षात् अक्षसम्बन्धः। अक्ष नाम श्रोत्रसम्बन्धो अनुभूयते, अतः द्रव्यत्वं। घटो द्रव्यमेव अनेन हेतुना। एवं च तत्र साक्षात् अक्षसम्बन्ध साक्षात्कार्यत्वमपि वर्तते, एवं द्रव्यत्वमपि वर्तते। शब्दस्यापि तथैव दृश्यते इति कृत्वा अनुमानो विरोधोऽपि अस्ति। अन्यदपि एकं प्रदर्श्यते। शब्दः द्रव्यं सत्त्वे सति अनाश्रयत्वात्। द्वितीयं तादृशमेव, तादृशप्रमेयघटितमेव। सत्ता तु अनुभूयते, तस्य विद्यमानत्वम् अनुभूयते, परन्तु केवलस्य अनुभवः भवति अनाश्रयत्वात्। तस्य आश्रयतया कश्चन इदानीं न अनुभूयते इन्द्रियेण। एतस्मादपि तस्य द्रव्यत्वं सिद्ध्यति। उदाहरणतया गगनं प्रदर्श्यते। गगनस्य विद्यमानता वर्तते, तस्य अनाश्रयतया प्रतीयमानता वर्तते, अतः तस्य स्वतन्त्रतया द्रव्यत्वं स्वीकृतं। तद्वदेव अत्र इत्यादि अनुमानविरोधोऽपि। एवञ्च अनुमानविरोधोऽपि वर्तते। न चास्य अनाश्रयत्वम् असिद्धमिति वाच्यम्। इदानीं भवता अनाश्रयत्वम् उच्यते, अनेन हेतुना द्रव्यत्वं साध्यते, परन्तु अनाश्रयत्वं तु असिद्धं खलु इत्युक्तौ प्रतीतिविरोधात्। प्रतीतिः अस्ति, अनाश्रयतया एव प्रतीयमानत्वात् ज्ञाने तथैव विषयो भवति। केनापि शब्दस्य आश्रयतया किञ्चित् नैव कदाचित् श्रूयते वा गृह्यते वा, अतः आश्रयाभावादेव तस्य अनाश्रयत्वं प्रतीति बलात् एव अनाश्रयत्वं सिद्ध्यति। अतः तद्बलात् द्रव्यत्वमपि साधयितुं शक्यते, सिद्ध्यते। अपरम् अनुमानमपि प्रदर्श्यते। कथं गगनं तस्य आश्रयो न भवति इति। विमतं द्रव्यं नाम इदानीं भवता यत् शब्दाश्रयतया द्रव्यम् उच्यते तद् द्रव्यं शब्दस्य आश्रयः कथं न भवति इति उच्यते।
शब्दाश्रयो न भवति कुतः द्रव्यत्वात् संप्रतिपन्न द्रव्यवत् घट पटः न केनापि शब्दाश्रयतया प्रतीयते। यथा संप्रतिपन्न द्रव्यं पटः शब्दाश्रयतया न भवति तद्वदेव गगनं तस्य आश्रये इति बलात् कथम् अस्माभिः साधयितुं शक्यते। एवञ्च शब्दाश्रयतया तस्यापि स्वीकारो मास्तु। शब्दस्य द्रव्यत्वं भवतु तथा च तस्य निराश्रयस्य ग्रहणे कृते न कोऽपि क्लेशः। संप्रतिपन्नद्रव्यवत् इति निराश्रयत्वसिद्धेश्च। अनन्तरं बाधकम् अनुमानमेकं पूर्वपक्षितः प्रदर्श्यमानम् अस्ति। शब्दः कथं द्रव्यं न भवति इत्यस्य कृते शब्दः द्रव्यं न श्रोत्रग्राह्यत्वात् शब्दत्ववत् इति। अद्रव्यत्वं साध्यम् इति चेत् अनेन अनुमानप्रकारेण अद्रव्यत्वं सिद्ध्यति। कथमित्युक्तौ शब्दत्वं यदस्ति तत्र श्रोत्रग्राह्यत्वं वर्तते, तस्य जातिरूपत्वात् तत्र द्रव्यत्वं नास्ति। अतः श्रोत्रग्राह्यत्वद्रव्यत्वयोः व्याप्तिः तत्र निश्चीयते। एवञ्च तदनुसारं शब्दे अपि श्रोत्रग्राह्यत्वं वर्तते, अतः तस्य द्रव्यत्वं सिद्ध्यति खलु इति शङ्का। समाधानमपि अत्रैव अनेनैव अनुमानप्रकारेण तस्य अद्रव्यत्वं तस्य अगुणत्वमपि साधयितुं शक्यते इति अग्रे कथ्यते। शब्दः गुणो न भवति श्रोत्रग्राह्यत्वात् शब्दत्ववत् इत्युक्तौ शब्दत्वे श्रोत्रग्राह्यत्वं वर्तते, अद्रव्यत्वं वर्तते, परन्तु अगुणत्वमपि वर्तते। एवञ्च तेन श्रोत्रग्राह्यत्वेनैव हेतुना शब्दे अगुणत्वमपि सिद्ध्यति खलु, अतः शब्दः द्रव्यमेव। शब्दो गुणो न भवति श्रोत्रग्राह्यत्वात् शब्दत्ववत् इत्येताभ्याम् एव हेतुदृष्टान्ताभ्यां गुणत्वनिवृत्तेः अपि सुसाधनीयत्वात् उभयमपि गुणत्वनिवृत्तिरपि अनेनैव सिद्ध्यति। तस्मात् द्रव्यत्वं प्रमाणान्तरावसेयं तत्तु उक्तम्। अगुणत्वं यदा सिद्धं तदा तर्हि कुत्र कस्मिन् पदार्थे अन्तर्भावः इत्युक्तौ साक्षात् निराश्रयतया प्रतीयमानत्वात् गगनवत् द्रव्यमेव। इतः परं शब्दस्य विभुत्वं साध्यते। शब्दो विभुः स्पर्शानर्हः द्रव्यत्वात्। गगनस्यापि तथैव अनारम्भकत्वे सति अनवयवत् द्रव्यत्वात् वा आत्मवत् इति विभुत्वसिद्धिः। इदानीम् आत्मनि एतत् सर्वं वर्तते। स्पर्शानर्हः द्रव्यं वर्तते, केनापि आत्मनः स्पर्शो न कृतः न अनुभूतः, अतः स्पर्शानर्हः द्रव्यत्वं तत्र वर्तते। आत्मा च विभुः, अतः विभुत्वं सिद्ध्यति। एवमेव अनवयवद्रव्यत्वं वा अनारम्भकत्वे सति अनवयवद्रव्यत्वं स्वयमपि न आरब्धं भवति केनापि, तेन च न किञ्चित् आरभ्यते, तेनापि कस्यचित्। यथा यदि मध्यमपरिमाणवद्द्रव्यं भवति चेत् तत् केनचित् परमाणुसदृशेन द्रव्येण आरब्धं भवति, केनचित् किञ्चिच्च त्रेणुकादिकं वा आरभते, तदुभयमपि न दृश्यते। तर्हि मध्यमपरिमाणवत्तु नास्ति, सर्वत्र उपलभ्य अग्रे तदपि साध्यते। सर्वत्र उपलभ्यते इति कृत्वा अणुपरिमाणमपि नास्ति, एकस्मिन् एव काले बहुभिः उपलभ्यते इति कृत्वापि अणुपरिमाणं वक्तुं न शक्यते। अतः तत् विभु एव इति वक्तव्यम् आत्मवत्। न च द्रव्यत्वम् असिद्धं तस्य साधितत्वात्। तद् द्रव्यत्वं तु इदानीं पूर्वमेव साधितं वर्तते, अतः द्रव्यत्वम् अस्ति, परन्तु तस्य मध्यमपरिमाणवद्द्रव्यत्वं नास्ति, अतः तस्य विभुत्वसिद्धिः। एकस्यैव गकारस्य सर्वत्र अवस्थितैः अपि युगपत् उपलभ्यमानत्वाच्च महत्त्वसिद्धिः। महत्त्वसिद्धिः इत्युक्तौ परममहत्त्वसिद्धिः विभुपरिमाणसिद्धिः इत्यर्थः। एकस्यैव गकारस्य सर्वैः अनेकैः भिन्नदेशस्थितैः जनैः युगपत् एकस्मिन्नेव काले उपलब्धिः दृश्यते इति कृत्वा सर्वत्र एकः गकारः अस्ति इति ज्ञायते। नैयायिकाः पुनः एनमेव युगपत् उपलम्भं व्यक्तिभेदेन समर्थयन्ति। तत्र तु इयं रीतिः अस्ति, शब्दः उत्पद्यते, गुणः आकाशगुणः, अतः उत्पद्यते, भिन्न भिन्न तत्र व्यक्तिभेदः अपि सिद्ध्यति,
भिन्नदेशे अपि युगपद् उपलम्भः एकस्यैव शब्दस्य सर्वमपि उपलभ्यते व्यक्तिभेदेन गुणत्वात्। तस्य इदानीम् इदं प्रदर्श्यते। सा प्रक्रिया एतन्मते ये शब्दस्य विभुत्वं द्रव्यत्वं च स्वीकुर्वन्ति तन्मते कथम् इदम् उपलभ्यते इति प्रदर्शनार्थमेव इदमुच्यते। नैयायिकाः पुनः एनम् एव युगपद् उपलम्भं व्यक्तिभेदेन समर्थयन्ति। व्यक्तीनां च विनाशित्वम् अभ्युपगच्छन्ति। उत्पन्नो गकारः नष्टो गकारः इति साक्षात् उत्पन्नो शब्दः शब्दं मा कुरु इत्यादि अनेके व्यवहाराः तादृशाः सन्ति यैः इदम् अनुभूयते यत् शब्दः उत्पद्यते शब्दः नश्यति। तर्हि शब्दं मा कुरु इत्युच्यमाने प्रयत्नः उत्पादने अनुत्पादने च दृश्यते। तर्हि एतत् सर्वं किं गमयति? शब्दः उत्पद्यते इति गमयति। तर्हि कथं नित्यत्वं? व्यक्तीनां च विनाशित्वम् अभ्युपगच्छन्ति। उत्पद्यते नश्यति अतः विनाशित्वमपि आयाति। तर्हि एका शङ्का भवति, स एव अयं गकारः इति एका प्रत्यभिज्ञा अस्ति। तस्याः का गतिः? स एव अयमिति कदा भवितुमर्हति? यदा सः एकः एव भवति। अनेकेषु स एव अयमिति प्रतीतिः न भवति। तर्हि अस्यां प्रतिज्ञायां स्थितायां कथम् उत्पादविनाशशालित्वं वक्तुं शक्यते? तस्याः समाधानमिदानीं तन्मतरीत्या कथ्यते। स एव अयं गकारः इति प्रत्यभिज्ञानस्य तु जातिगोचरत्वम् अपि कल्पयन्ति। स एव अयं गकारः इत्युक्तौ सा व्यक्तिः वर्तते इति न अर्थः। तत् जातीयः अयं गकारः न तु सः एव। एवञ्च व्यक्त्यभेदः अत्र नावगम्यते, अपि तु सादृश्यं जातिः सा वर्तते इति कृत्वा साजात्यम् अवलम्ब्यते इति उच्यते। अतः इयं या प्रत्यभिज्ञा सा सजातीय शब्दविषयिणी न तु तत्शब्दविषयिणी। एतत् सर्वं कथम् एतन्मते उपपद्यते इति इदानीम् अग्रे निरूप्यमानम् अस्ति। तच्च अयुक्तं कथं यस्य हि प्रत्यभिज्ञानस्य बलवत् प्रमाणविरोधेन व्यक्तिगतम् एकत्वं गोचरीकर्तुम् अशक्यं तस्यैव जात्यात्मना एकगोचरत्व कल्पनं युक्तम्। यस्यां प्रत्यभिज्ञायां यद्विषयिणी इयं प्रत्यभिज्ञा तस्य यदि प्रमाणान्तरेण बलवत् प्रमाणविरोधेन किञ्चित् व्यक्तिगतम् एकत्वं साधयितुं वा स्वीकर्तुं वा न शक्यते तत्र जातिः वर्तते इति वक्तव्यम्। जात्यात्मना एकगोचरत्वपति नाम इयं सजातीयविषयिणी प्रतीतिः इति वक्तव्यम्। अस्माभिस्तु वक्ष्यमाणरीत्या तस्य एकस्यैव सतः इयं प्रतीतिः नाम तस्य एकत्वे किञ्चित् प्रमाणविरोधो कथं नास्ति इति प्रदर्श्यमानं वर्तते। यदि एवं न स्वीक्रियते कः क्लेशः? प्रत्यभिज्ञायां विषयीभूतस्य एकत्वे यदि किञ्चित् बाधकं न भवति चेदपि तस्य जाति विषयकत्वमेव एकत्वप्रतीतेः स्वीक्रियते चेत् कः क्लेशः इत्युक्तौ सर्वत्र तादृशस्थले इदमेव आपादयितुं शक्यते। यथा सोऽयं देवदत्तः इत्यत्र कथम् इयं प्रतीतिः साजात्यं नावलम्बते अपि तु व्यक्त्यभेदमेव इत्यत्र किं प्रमाणम् इत्युक्तौ व्यक्तिः इयम् एका एव वर्तते इत्यत्र अस्माकं प्रमाणमस्ति। तस्य वर्णस्वरादिना तस्य आकार तस्य रूपादिना सर्वेण इदम् अनुमीयते यत् अयं स एव अस्ति। एवञ्च प्रमाणेन इयं व्यक्तिः एका इति सिद्धं। तस्मात् तत्र जातिः सजातीयः वर्तते इति न अस्माभिः उच्यते। तर्हि तद्वदेव अस्माकमपि स्थितिः। अन्यथा सर्वत्रापि जात्यात्मना प्रत्यभिज्ञानकल्पने सोऽयं देवदत्तः इत्यादावपि तथात्वप्रसङ्गात् नाम सजातीयत्वप्रसङ्गात् न चात्र बाधकप्रमाणं किञ्चित् उपलभ्यते। अयं शब्दः सजातीयः अस्ति न तु सः इति इत्यत्र किं बाधकं प्रमाणम् उच्यते? अस्माभिः प्रमाणम् अस्ति बाधकं प्रमाणम्। उत्पन्नः शब्दः नष्टः शब्दः इति प्रतीतिरेव बाध्यते। प्रतीत्या इदं बाध्यते एकत्वं। तस्य इदानीं प्रत्याख्यानं वक्तव्यम्। ननु उत्पन्नः शब्दः विनष्टः शब्दः इत्यादि प्रत्ययः अत्र बाधकः इति चेत् न।
कथमयं प्रत्ययः न बाधको इत्युक्तौ नित्यविभुत्वेन सम्मतानाम् अपि गगनादीनां खननपूरणान्तरभवस्य खननपूरण अनन्तरभवस्य जननविनाशप्रत्ययस्य इव अभिव्यञ्जक सान्निध्य सद्भाव निबन्धनत्वात् तस्य उत्पन्नः विनष्टः इति प्रतीतिः व्यक्तेः अनित्यत्वं न साधयति, उत्पादविनाशं न साधयति इत्यस्य कृते उदाहरणं प्रदर्श्यते। यथा कूपखननं क्रियते तदा कूपाकाशः प्रतीयते, कूपस्य पूरणं क्रियते पुनश्चेत् कूपाकाशः न प्रतीयते। किमत्र कूपाकाशः उत्पन्नः नष्टः इति व्यवहारः इति वक्तुं शक्यते वा? न। किमस्ति तर्हि? अभिव्यञ्जकस्य सद्भाव असद्भावाभ्यां, नाम अवच्छेदक उपाधेः सद्भाव असद्भावाभ्यां तस्य सद्भाव असद्भावः प्रतीतिः अप्रतीतिश्च सा एव स्थितिः शब्दस्य विषये अस्माभिः अङ्गीक्रियते। शब्दस्य अभिव्यञ्जकं यदा उत्पद्यते तदा शब्दः अनुभूयते, अभिव्यञ्जकतिरोधाने न अनुभूयते। अतः अभिव्यक्तिविषयिणी सा उत्पन्नविनाशप्रतीतिः, उत्पादविनाशप्रतीतिः। नित्यशब्दः सत्त्वे सति इदानीं नित्यत्वे अनुमानम् उच्यते। नित्यः शब्दः सत्त्वे सति अकारणत्वात् व्योमवत् इति नित्यत्वसिद्धिः। गगनवदेव वर्तते इति प्रतीयते, अकारणत्वं तस्य कारणं च नोपलभ्यते, उपादानं किञ्चित् नोपलभ्यते, परन्तु प्रतीतिः वर्तते, तर्हि नित्यत्वं सिद्ध्यति। शब्दः नित्यः सत्त्वे सति अकारणत्वात् तस्य कारणं नोपलभ्यते, यथा व्योम्नः नोपलभ्यते तद् एवं च नित्यत्वं सिद्ध्यति। इदानीं कारणम् अस्ति इति आदाय पुनः अत्र शङ्का क्रियते, भोः ताल्वादि व्यापारः अस्ति खलु कारणत्वेन अनुभूयमानः, तर्हि कथं कारणं नास्ति इति भवता उच्यते? इदानीं तस्य कृते पुनः समाधानं वक्तव्यं। न च ताल्वादिव्यापाराणां कारणत्वदर्शनात् अकारणत्वम् असिद्धम् इति वाच्यम्। अकारणत्वं यद् भवता उच्यते नाम कारणस्य अनुपलम्भो यः उच्यते तद् वर्तते खलु ताल्वादिव्यापारेण शब्दः उत्पन्नः इति प्रतीतिः। तदा उच्यते व्यापारः वर्तते, अयं व्यापारस्तु उत्पादकः न इति अग्रे उच्यते। ताल्वादिव्यापाराणां खननादेः मूलोदक अभिव्यञ्जकत्वस्यैव उपपत्तेः। यथा कूपखनने कृते तत्र जलं लभ्यते अस्माभिः, किम् इदं जलं कूपखननेन नाम खननरूपव्यापारेण उत्पन्नमिति उच्यते अस्माभिः? तथा तु न प्रतीतिः, उपलब्धम् अस्माभिः खनने कृते। तर्हि खननव्यापारः यथा तस्य उपादानं न भवति, उत्पादकं न भवति, किन्तु अभिव्यञ्जकव्यापारः यथा तत्र अङ्गीक्रियते तद्वदेव ताल्वादिव्यापारः उच्चारणप्रक्रियाया वर्तते। सा न शब्दम् उत्पादयति अपितु अभिव्यञ्जयति। ताल्वादिव्यापाराणां खननादेः मूल उदकाभिव्यञ्जकत्ववत् अभिव्यञ्जकत्वस्यैव उपपत्तेः। ताल्वादिव्यापारः शब्दकारणं न भवति। इदानीम् अनुमानं प्रदर्श्यते व्यापारः कारणं न भवति इत्यत्र अत्र कारणशब्देन उपादानकारणम् अभीष्टं वर्तते। तत्र निमित्तकारणेषु व्यापाराणां वा एतादृशानां प्रक्रियाणाम् अधिश्रयणादि व्यापाराणां यथा अन्तर्भावो भवति तथा तु अत्र स्थितिर्नास्ति, उपादानं तद् न भवति इत्येव प्रदर्शनीयमस्ति। एवञ्च ताल्वादिव्यापारः शब्दकारणं न भवति। कुतः? व्यापारत्वात्, सम्प्रतिपन्नव्यापारवत् इत्यकारणत्वसिद्धेश्च। अन्यत्र बहुत्र दृश्यते अवान्तरक्रियाकलापः न तस्य उपादानं भवति, अतः तादृशं गगनवत् उपादानं किञ्चित् न लभ्यते इति कृत्वा नित्यम्। ननु ताल्वादिव्यापारः शब्दकारणं भवति। इदानीं ताल्वादिव्यापारस्य शब्दकारणत्वं न केवलम् अभिव्यञ्जकत्वम् अपि तु उत्पादकत्वम् उच्यते। मास्तु नाम उपादानोपलम्भः, अयं व्यापारस्तु उत्पत्तिविषयक एव इति आदाय पुनः शङ्कते। ननु
ताल्वादिव्यापारः शब्दकारणं भवति। कथं? शब्दस्य तदनन्तरभावित्वात् सामान्यमुखव्याप्तिः एतदर्थं प्रदर्श्यते। यः यदनन्तरभावी सः तत्कारणकः। यथा कुलालव्यापारानन्तरभावी घटः तत्कारणकः इति तस्य कारणत्वमपि साध्यम् इति चेत् इत्युक्तौ ताल्वादिव्यापारे कृते सति शब्दः अनुभूयते उत्पन्नः सन् इति ते कथयन्ति। तदभावे च तस्य अभावः दृश्यते। एवञ्च अन्वयव्यतिरेकौ स्तः। एवञ्च यथा कुलालव्यापारे कृते घटस्य उत्पत्तिः तदभावे च अभावः, एवमेव कुलालव्यापारः तत्र कारणतया निश्चीयते। तद्वदेव अयं यः व्यापारः अस्ति ताल्वादिव्यापारः सः शब्दस्य उत्पादकः इति अवगन्तव्यम् इति शङ्का। सामान्यमुखव्याप्तिः प्रदर्शिता यो यदनन्तरभावी स तत्कारणकः। एवमेव लोके दृष्टम्। इयमेव अन्वयव्यभिचार प्रतीतिः अस्माभिः दृष्टा कारणत्वावग्रहे। तर्हि तथैव कर्तव्यम्। अस्यापि बाधा प्रदर्श्यते इति चेत् न मूलोदकादौ व्यभिचारात्। एवं सत्यपि मूलोदकेऽपि तत्सत्त्वे तत्सत्त्वं तदभावे तदभावः दृष्टः, परन्तु न तत्र उत्पादविनाशः अभ्युपगन्तुं शक्यते। तर्हि यथा तत्र उपलब्धिमूलकमेव तत् उपलब्ध्यर्थम् अभिव्यञ्जकं, तथा अत्रापि अभिव्यञ्जकमेव एतत् सर्वं भवतु। एवञ्च शब्दः उत्पद्यते इति तु एतावता न सिद्ध्यति। न उत्पद्यते, तस्य आश्रयः अन्यो नास्ति, तद्द्रव्यञ्च वर्तते, तस्य सर्वत्र उपलब्धिः वर्तते, अतः तस्य नित्यत्वमपि सिद्ध्यति, विभुत्वञ्च सिद्ध्यति। इदानीं पुनः इतोपि शङ्का अवशिष्यते। न च ताल्वादिव्यापाराणाम् अभिव्यञ्जकत्वे शब्दानां विभुत्वात् अभिव्यक्तस्य वर्णस्य सर्वोपलभ्यत्वप्रसङ्गः। इदानीम् अन्यया विधया इदं शङ्क्यते। भवता उच्यते शब्दः विभुद्रव्यम्। तर्हि यदा एकदा ताल्वादिव्यापारेण शब्दाभिव्यक्तिः जाता, तस्य च विभुत्वात् सर्वैः शब्दः सर्वत्र शब्दोपलब्धिः। नाम विभुद्रव्यं तु सर्वत्र वर्तते जगति, तर्हि तस्य सर्वत्र प्रतीतिः स्यात्। इदं तु प्रतीतिविरुद्धं वर्तते, न सर्वत्र प्रतीयते। अभिव्यक्तः सन् सर्वत्र प्रतीयात् नाम, परन्तु न प्रतीयते। यस्मात् सर्वत्र न प्रतीयते तस्मात् भवता इदं विभु नास्ति, नित्यं नास्ति इत्येव वक्तव्यम्। अभिव्यङ्गे सति अभिव्यक्ते सति सर्वत्र तेन भाव्यम्। तदा उच्यते सर्वोपलभ्यः सर्वत्रोपलभ्यः उभयमपि आपादयितुं शक्यते। अत्र तस्य समाधानं किम्? ताल्वादिव्यापारोत्पन्न ध्वनिश्रोत्रसंयोगस्यैव अभिव्यञ्जकत्वाङ्गीकारात् ध्वनीनां वायुविशेषत्वात् तत्प्रेरकताल्वादिव्यापारबलानुसारेण अदूरश्रवणादिव्यवस्थोपपत्तेश्च। अस्माभिः यः व्यवस्था अन्यथा सम्पाद्यते, तत्र ध्वनिः शब्दस्य वायोः एकः गुणः, सः उत्पद्यते ताल्वादिव्यापारेण। एवञ्च ताल्वादिव्यापारेण ध्वनेः उत्पत्तिः, ध्वनिश्च वायु विद्यमानः ध्वनिः श्रोत्रसंस्कारं जनयति। तत्र स्थिमिताः ये वायवः तेषाम् अपसारणेन शब्दं च अभिव्यञ्जयति। शब्दाभिव्यक्तौ श्रोत्रसंस्कारे जाते, इयमेव अभिव्यक्तिः श्रोत्रसंस्कारः। श्रोत्रसंस्कारे जाते स्थिमितवायुनिरासे सति निवर्तने सति यावत्पर्यन्तं सः ध्वनिः तिष्ठति, तत्र यावत् दूरं च सः गच्छति, यावतां च श्रोत्राणां संस्कारः तेन क्रियते, तत्रैव केवलम् उपलब्धिः भवति। यावत् ध्वनिः तिष्ठति तावद् उपलब्धिः, ध्वनिव्यापारे उपरते शब्दोपलब्धिर्नास्ति इति प्रक्रिया स्वीक्रियते चेत् सर्वत्र उपलब्धिः, सर्वैः उपलब्धिः वार्यते। एवं यत् क्षणिकत्वम् अवगम्यमानं तदपि बाधते। तद् न शब्दवृत्ति अपि तु ध्वनिवृत्तिः। ध्वनीनां वायुविशेषत्वात् तदेव उच्यते ताल्वादिव्यापारोत्पन्नध्वनिः
ताल्वादि व्यापारोत्पन्न ध्वनि श्रोत्र संयोगः, ध्वनि श्रोत्र संयोगः एव अभिव्यञ्जनं नाम एतादृश संस्कारे कृते किं भवति, अभिव्यक्तिः भवति, शब्दः श्रूयते इति। ध्वनीनां वायुविशेषत्वात् तत्प्रेरक ताल्वादि व्यापार बलानुसारेण, यावत् बलं व्यापारे, ताल्वादि व्यापारे उच्चार इति उच्चारणकर्तरि तावत् दूरं तद्गच्छति। अदूरश्रवणादि व्यवस्था उपपद्यते, म्हणजे दूरं यावत् बलं तावत् दूरं दूरतरं श्रूयेत। बला यादृशं तस्य उत्पत्तिः, ध्वनेः उत्पत्तिः तादृशेन ध्वनिना तावत् दूरं गत्वा सः शब्दः उत्पाद्यते, अभिव्यज्यते। एवञ्च या वीचितरङ्गन्यायेन अस्माभिः तत्र प्रक्रिया सम्पाद्यते, कदम्बमुकुलन्यायेन वीचितरङ्गन्यायेन, सा ध्वनिविषये सम्पाद्यते चेत् सर्वापि व्यवस्था तथैव सिद्ध्यति। तदेव मूलसम्मतिः अत्र प्रदर्श्यते। यदाह भाष्यकारः अभिघातेन हि प्रेरिताः वायवः स्तिमितानि वायवन्तराणि प्रतिबाधमानाः सर्वतो दिक्कान् संयोगविभागान् उत्पादयन्तो यावद्वेगम् अपि प्रतिष्ठन्ते अनुपरतेष्वेषु शब्दः उपलभ्यते न उपरतेषु। अत्र सर्वमपि संगृहीतं वर्तते। अभिघातेन वायुप्रेरणं, तत्र च ध्वनिविशेषस्य उत्पत्तिः गुणस्य तस्य, तेन किं क्रियते, श्रोत्रगतस्तिमितवायोः तं प्रतिबाधन्ते इत्युक्तौ तस्य अपसारणं कुर्वन्ति। तथा सति सर्वतो दिक्कान् संयोगविभागान् उत्पादयन्तु, न सर्वतो दिक्कान् इति वीचितरङ्गन्यायो वा कदम्बमुकुलन्यायो वा, इदं क्वचित् एकदेशे एव जायते इति न, सर्वत्र भवति। अतः सर्वत्र तादृशाः संयोगविभागाः उत्पद्यन्ते। ते च संयोगविभागाः यावद् वर्तन्ते तावत् प्रतीतिः। अनुपरतेष्वेव शब्दः, तादृशसंयोगविभाग नाम सः यः ध्वनिव्यापारः सः यावद् वर्तते तावदेव शब्दप्रतीतिः, तन्नाशे शब्दप्रतीत्यभावः। इदानीं पुनः अन्यया रीत्या अत्र शङ्का उपस्थाप्यते, भवतु इदमपि, परन्तु अस्माभिः एवमपि दृष्टं वर्तते, एकस्यैव शब्दस्य, एकस्यैव वर्णस्य धर्मभेदेन भेदः ज्ञायते। यथा न च एकस्यैव गकारस्य तीव्रतर मंदतरत्वादि विरुद्धधर्मानुपत्तेर्भिन्नाः एव ते गकाराः इति वाच्यम्। तीव्रम् उच्चारयति, मन्दम् उच्चारयति, अथवा उच्चैः इत्यादि ये अस्माभिः व्यवहारः क्रियन्ते, उदात्तानुदात्तादिपि सर्वेपि व्यवहारः, उच्चैरादि सर्वेपि व्यवहारः, एतेषां का गतिः, वेगेन वदति, शनैः वदति इत्यादिकं तद्विषये उच्यते। यदि एकैव गकारः तर्हि एकस्मिन्नेव गकारे एते विरुद्धधर्माः कथं भवेयुः? अतः यस्मात् धर्मभेदः उपलभ्यते, एककालावच्छेदेन च कश्चन मन्दतया उच्चारयति, कश्चन तमेव गकारं तीव्रतया उच्चारयति इति, तर्हि एककालावच्छेदेन तु विरुद्धधर्मोपलब्धिः एकस्मिन् कथं भवेत्? अतः भेद एव अस्ति इति शङ्का। तस्याः समाधानं किम्? एकस्मिन्नेव मुखे मणिदर्पणकृपाणाद्यभिव्यञ्जकभेदेन भिन्नत्वप्रतीतिवत् तदभिव्यञ्जकध्वनिधर्मसमारोपेण वर्णेऽपि भिन्नत्वप्रतीत्युपपत्तेः। एकमेव मुखं मणौ अन्यादृशं दृश्यते, दर्पणे शुद्धतरं दृश्यते, कृपाणे पश्यमानेऽपि अन्यया रीत्या दृश्यते, तत्र आकारभेदोऽपि भवति क्वचित्, मुखेऽपि कश्चन तस्य प्रतिबिम्बस्य नाम प्रतिबिम्बग्राही यद् वस्तु वर्तते तस्य यथा स्वभावः तदनुसारेण कदाचित् मणौ दृश्यते चेत् तत्र वर्णोऽपि अन्यादृशो दृश्यते, एवं रीत्या। परन्तु एतावता न तत्र व्यक्तिभेदः आयाति। यथा तद्वदेव तत् प्रतिबिम्बग्राही वस्तु यथा वर्तते तद्वदेव अभिव्यञ्जकमिदं यत् वर्तते तदनुसारेण एते धर्माः तत्र प्रतीयन्ते। अभिव्यञ्जकः मन्दश्चेत् तर्हि मन्दशब्दः प्रतीयते। एवञ्च एते सर्वेपि तीव्रमन्दत्वादयः ध्वनिधर्माः वर्तन्ते, तद्वशात् सः वाक्शब्दोऽपि तथैव प्रतीयते। इदम् उदाहरणं प्रदर्शितमस्ति। अतः व्यक्तिभेदः अभिव्यञ्जकभेदेन
आपादयितुं न शक्यते। एवञ्च अभिव्यञ्जकभेदेन भिन्नत्वप्रतीतिवत् तद् अभिव्यञ्जकध्वनिधर्मसमारोपेण वर्णेऽपि भिन्नत्वप्रतीत्युपपत्तिः। अतः इयं प्रतीतिरपि अभिव्यञ्जकविषयिणी वर्तते, न तु शब्दविषयिणी। तत्रापि पुनः अग्रे प्रदर्श्यते ज्वालैकत्वप्रत्यभिज्ञानवत् भ्रान्तिमूलमिदं वर्णैकत्वप्रत्यभिज्ञानं भवता सोऽयं गकारः इति प्रत्यभिज्ञाम् आदाय एव एतत् सर्वं साध्यमानं वर्तते। तर्हि यथा ज्वालैकत्वं वस्तुगत्या ज्वालैकत्वं नास्ति, प्रतिक्षणं शीर्यमाणं वर्तते। तत्र इन्धनस्य प्रतिक्षणं शीर्यमाणत्वात् तत्र नूतनः एव ज्वाला वर्तते, नूतना एव इति अवगम्यते। परन्तु वस्तुगत्या सा भ्रान्तिः एव, न ज्वालैकत्वं वर्तते। एका एव इति या प्रतीतिः भवति, प्रत्यभिज्ञा भवति, सैव ज्वाला इति, सा भ्रान्तिः। तर्हि तद्वदत्र भवतु। ज्वालैकत्वप्रत्यभिज्ञावत् भ्रान्तिमूलमिदं वर्णैकत्वप्रत्यभिज्ञानम् इति न वाच्यं। कुतः? प्रत्यभिज्ञायाः भ्रान्तित्वे अपि कारणानि सन्ति। कदा प्रत्यभिज्ञा भ्रान्तिः भवति, कदा न भवति इति इदानीं प्रदर्श्यते। कारणदोष बाधकप्रत्यययोः अन्यतरस्य अभावे भ्रान्तिमूलत्वकल्पनानुपपत्तेः। कारणदोषो वा वक्तव्यः, बाधकप्रत्ययो वा वक्तव्यः प्रत्यभिज्ञायाः भ्रान्तित्वे। तदुभयमपि अत्र नास्ति इति प्रदर्श्यते। तत्र कथमस्ति ज्वालाप्रत्यभिज्ञायां तदपि प्रदर्श्यते। ज्वालैकत्वप्रत्यभिज्ञानं हि ज्वालायाः विशीर्यमाण अवयवत्वदर्शनात्। कथं सा भ्रान्तिः इत्युक्तौ अवयवविशरणं तत्र दृश्यते। काष्ठस्य अथवा यदि तैलादि इन्धनं भवति तस्य विशरणं दृश्यमानं वर्तते। तर्हि तत् तेन इदम् अवगम्यते यत् प्रतिक्षणं भिद्यते इति। अतः एतादृशः कारणदोषः तत्र वर्तते। ज्वालैकत्वप्रत्यभिज्ञानं हि ज्वालायाः विशीर्यमाण अवयवत्वदर्शनात् तेन अवयविविशरणस्यापि अनुमेयत्वात् एकस्यामेव वर्तिकायां ज्वलद्दीपनिर्वाणे इदमन्यत् एका एव वर्तिका वर्तते, तत्र मध्ये निर्वापः कृतः। ज्वलद्दीपनिर्वापणे दीपान्तरोद्दीपने च पुनः तस्य प्रदीपनं कृतं। विहितेऽपि एवं कृतेऽपि यः एतद्व्यापारं न दृष्टवान् तद् अनवलोकयतः सैवेयं ज्वाला इति पूर्ववदेव प्रत्यभिज्ञानदर्शनाच्च। एवञ्च सः यदा न जानाति तदा तु इयमेव इति वदति, सैव ज्वाला इति वदति। एवञ्च विषयगत अयं कारणस्य दोषः। विषयगत सादृश्यादिदोषनिबन्धनं। विषयगतसादृश्यं नाम प्रतीतौ या ज्वाला विषयीभूता वर्तते तत् सादृश्यं। पूर्वज्वाला च इयं ज्वाला अन्या एव वर्तते, परन्तु सादृश्यवशात् एकत्वप्रतीतिः। एवञ्च अयं दोषः वर्तते तत्र। तस्मात् इयं ज्वालैकत्वप्रत्यभिज्ञा इति वक्तव्यम्। सैवेयं ज्वालेति पूर्ववदेव प्रत्यभिज्ञादर्शनात् विषयगतसादृश्यादिदोषनिबन्धनम् इति शक्यावगमम्। गकारप्रत्यभिज्ञाने तु विनाशप्रतिनियतलिङ्ग अदर्शनात् विषयदोषकारणदोषयोः अन्यतरस्य अदर्शनात् न भ्रान्तिमूलत्वकल्पनम् उपपद्यते। अत्र तु एतादृशं किञ्चित् नास्ति। गकारप्रत्यये विनाशकस्य यथा तत्र वर्तते अवयवविशरणादिकं, तथा अवयवविशरणादिकम् अत्र किञ्चित् न उपलभ्यते। तादृशं किञ्चित् गमकं लिङ्गमपि अत्र न दृश्यते। बाधकप्रत्ययोऽपि अत्र नास्ति इति कृत्वा व्यक्तीकत्वं वक्तुं न व्यक्तीकत्वमेव वृत्तिभेदः इति वक्तुं न शक्यते। तस्मात् अखिललोकैरपि युगपद् उपलभ्यमान अयम् एक एव गकारः। किञ्चिदेव अस्ति। अपि च शब्दोत्पत्तिपक्षे अयं विशेषः तत्र बाधकत्वेन उच्यते। शब्द उत्पत्तिपक्षे ये शब्दः उत्पन्नो भवति तत्र कः दोषः इत्युक्तौ प्रथमस्य शब्दस्य ताल्वादिव्यापार उत्पाद्यत्वं। प्रथमशब्दः उच्चारणकाले ताल्वादिव्यापारेण उत्पद्यते। उत्तरेषां शब्दोत्पाद्यत्वम् इत्येव तत्र दृष्टं, शब्दजः शब्दः इत्यादिना।
अन्त्येतरस्य कार्यविनाशित्वम्, अन्त्येतरस्य नाम अन्तिमशब्दस्य कार्यविनाशित्वम्, अन्त्यस्य कारणविनाशित्वम्, अन्त्येतरस्य नाम अन्त्येतरस्य इत्युक्ते प्राग्भाविनाम् उत्तरोत्तरशब्दविनाश्यत्वं योग्यविशेषणानां विशेषगुणानाम् इति नियमानुसारेण, अन्त्यस्य कारणविनाशित्वम् इत्यादिकं सर्वं कल्पनीयम्। एवं श्रोत्रसमवेतस्यैव ग्राह्यत्वम्, सर्वत्र आकाशः वर्तते परन्तु उत्पद्यमानः शब्दः कदा श्रूयते, मध्यतनीयः विचित्रङ्गन्यायेन मध्ये यः प्राप्यमानः सः न श्रूयते, श्रोत्रस्थितः श्रोत्रसमवेतः एव श्रूयते इत्यादि विचित्रङ्गन्यायेन कदम्बमुकुलन्यायेन वा आरभ्यत्वम् इत्यादि बहुतर अदृष्टकल्पनाभयात् नित्यत्वं नित्यत्वपक्षमेव वयम् आद्रियामहे इति सिद्धाः शब्दस्य द्रव्यत्व नित्यत्व सर्वगतत्वादयः। एवञ्च एतादृश अनेक अदृष्टकल्पनापेक्षया नित्यत्वाश्रये अयमेव इदमेव लाघवं वर्तते। प्रत्यक्षादि लाघवं प्रमाणं न भवति परन्तु प्रत्यक्षादि विरोधवशात् प्रदर्शितरीत्या नित्यत्व विभुत्व एवं द्रव्यत्वं सिद्ध्यति। स च अयं द्विविधः इति अग्रे कथ्यते। द्विविधः शब्दः भवति, इदानीं तत्तु आयातमेव वाचक अवाचकभेदेन यथा तत्र उच्यते तथा ध्वन्यात्मकः न वाचकः वर्णात्मकस्तु वाचकः भवति। स च ताल्वादिव्यापारेण जन्यध्वनिना अभिव्यक्तो भवति। अतः स सर्वोऽपि वर्णात्मकानां शब्द इदम् एकं स पुनरयं शब्दो वाचक अवाचकभेदेन द्विविधो भवति। तत्र अवाचको भेरिप्रहरणादिजन्यध्वनिव्यङ्ग्यः, अस्माभिः ध्वन्यात्मको वर्णात्मकश्च शब्दः इति उच्यते परन्तु सः अपि अवाचकशब्दः यः तत्र मृदङ्गादौ उत्पद्यमानो नाम मृदङ्गादिना यः ध्वनिः उत्पद्यते तेन ध्वनिना अभिव्यक्तः सः अवाचकः। यत्र तु ताल्वादिव्यापारेण उत्पद्यमानध्वनिना अभिव्यक्तिः सः वाचकशब्दः वर्णरूपः। वर्णात्मकानां शब्दानां सम्भूयैकार्थवाचिनां समाहारं पदं प्राहुः आचार्यमतकोविदाः। अन्तिमः विषयः अत्र कः, वर्णात्मकशब्दत्वम् अत्र अस्ति। यतोहि सामान्यतः इदं दृष्टम्, अवयवी कश्चन उत्पन्नः शब्दः गोशब्दः गकारोत्तरवर्ती ओकार, इदानीं विभक्तिः योज्यते चेत् तदपि सर्वमायाति। शक्तं पदमिति विचारः क्रियते चेदपि अनयोः द्वयोः गोशब्दरूप अतिरिक्त वर्णातिरिक्त अवयवी रूप शब्द आरंभे कारणत्वं वक्तव्यं घटकत्वेन, परन्तु अनयोः सह स्थितिरेव नास्ति। अवयवी अवयवभावः कदा भवति, यदा अवयविनम् अनुभवामहे तदा तदन्तः पाति अवयवाः तत्र भवन्ति। परन्तु गोशब्दस्य अवयवी यदि पृथक् अस्ति इति स्वीक्रियते तर्हि अवयवास्तु वर्णात्मकाः, ते तु नष्टाः। कथं तर्हि तस्य आरम्भकत्वम् अवयव्यारब्ध आरम्भकत्वम्, अतः इदमपि न सम्भवति। अतः क्रमेण क्रमविशेषे अनुपूर्विबद्धैः वर्णैः एव अर्थप्रतीतिः भवति। या च प्रक्रिया तत्र स्वीक्रियते पूर्वपूर्ववर्णजनितसंस्कारेण सह अन्तिमवर्णेन एका सर्वापि सर्ववर्णविषया समूहालम्बनस्मृतिवत् एका स्मृतिः जन्यते। तैश्च स्मृतैः वर्णैः अर्थप्रत्ययो भवति। अतः वर्णात्मकशब्दवादिनः अत्र सन्ति। वर्णात्मकानां शब्दानां सम्भूय एकार्थवाचिनां सम्भू नाम तेषां समुदायः कथं स्मरणे, समाहारं समुदायं पदं वदामहे राहुः आचार्यमतकोविदाः। इतः परम् अग्रे अन्यो विषयः। एतावानेव अत्र निरूपणीयमासीत्। एवञ्च शब्दविषये तस्य द्रव्यत्वं विभुत्वं नित्यत्वम् उच्चारणादिप्रक्रियाः, तस्य वाच्यवाचकभावः, अत्र च शक्तिः शब्दे या तत्र ईश्वरसङ्केतरूपा उच्यते सा अत्र प्रत्यायकत्वं प्रत्यायप्रत्यायकभावायाः शब्दार्थयोः सम्बन्धः सैव शक्तिः अतिरिक्तः पदार्थः इति तन्मतरीत्या अस्ति। एतावदेव शब्दविषये आसीत्। इदानीं किञ्चित् प्रष्टव्यं चेत् तत् कर्तुं शक्यते।
अन्यथा विरमामः। प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते। नमस्ते आचार्यः। प्रायः प्रश्नाः अग्रेपि प्रष्टुं शक्यन्ते इति कृत्वा अत्रैव समाप्तिं गच्छामः। ओम्। धन्यवादसमर्पणकार्यक्रमः इदानीं प्रचाल्यते। वेदविज्ञानशोधसंस्थानतः कर्णाटकविश्वविद्यालयतश्च आयोजिता इयं कार्यशाला। अस्याः कार्यशालायाः आगमपरिच्छेदस्य उपान्त्यभागम् अध्यापितवन्तः आचार्याः विजयशर्माणः। तेभ्यः वेदविज्ञानगुरुकुलपक्षतः, शोधसंस्थानपक्षतः, कर्णाटकविश्वविद्यालयपक्षतः, अस्माकं सर्वेषां श्रोतॄणां च पक्षतः हार्दान् धन्यवादान् समर्पयामि। अतीव सरलरीत्या सर्वेषाम् अवबोधः भवतु इति धिया इतोपि अग्रिमविषयानपि शब्दस्य द्रव्यत्वं कथं भवति, विभुत्वं कथं, नित्यत्वं कथम् इमे विषयाः अपि एभिः प्रतिपादिताः। एतैः वयम् अनुग्रहिता नाम कृत ज्ञानाः इति मन्ये। महान् धन्यवादः आचार्याः, महान् धन्यवादः। भवतामपि सर्वेषां कृते धन्यवादाः। श्रोतृवृन्देभ्यः आयोजकवृन्देभ्यश्च नमो नमः। अत्र मङ्गलपुरस्सरम् इयं कक्षा समाप्तिम् इष्यति। आचार्यमतपाथोधौ बालानपि निनीशतां भीमतां कोऽपि गोपालपोतः पोतैवास्तु नः। धन्यवादाः।